सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। सर्वेभ्यः स्लैड् दृश्यते इति चिन्तयामि। एतावत्पर्यन्तं त्रयोदशेषु श्लोकेषु इतः परं निरूप्यमाणं विषयं प्रति पीठिकाम् उपस्थापितवन्तः आचार्याः। यथा पूर्वतनं श्लोकं पश्यामः चेत् अर्थस्य निश्चयो दृष्टः विचारेण हितोक्तितः न स्नानेन न दानेन प्राणायामशतेन वा इति उक्त्वा केन मोक्षावाप्तिः मोक्षस्य प्राप्तिः केन उपायेन भवति इति विचारम् आचार्याः निरूपितवन्तः। इतः परं मोक्षे कः अधिकारी, कः नाम अधिकारः इति विचारस्य निरूपणं कर्तुमिच्छन्ति। अनेन 14 श्लोकेन सः विचारः आरभ्यते। आदौ श्लोकं पाठयामि। एकः कश्चन अन्म्यूट् कृत्वा श्लोकस्य अनुवादं करोतु। अन्ये अन्म्यूट् कृत्वा एव वदन्तु। प्रत्येकं कक्षम् एकैक अनुवादं करोतु इति व्यवस्था भवतु। अधिकारिणमाशास्ते फलसिद्धिर्विशेषतः उपायादेशकालाद्याः सन्त्यस्मिन् सहकारिणः। समीचीनम्। अस्तु, इदानीम् अन्म्यूट् कुर्वन्तु। अहं पुनरेकदा पठामि। अधिकारिणमाशास्ते फलसिद्धिर्विशेषतः उपायादेशकालाद्याः सन्त्यस्मिन् सहकारिणः इति अयं 14 श्लोकः। अनेन अधिकारिणः निरूपणम् आरम्भं कुर्वन्ति। अस्य अन्वयं यदि अवलोकयामः, फलसिद्धिः अधिकारिणं विशेषतः आशास्ते, अस्मिन् देशकालाद्याः उपायाः सहकारिणः सन्ति इति अस्य श्लोकस्य योजना वर्तते। अत्र अवलोकयन्तु। फलसिद्धिर्नाम मोक्षः एव विवक्षितः वर्तते। वयं वेदान्तानाम् अध्ययनं कुर्वन्तः एतैः वेदान्तैः ब्रह्मविषयकं ज्ञानम् आत्मसाक्षात्कारः यः निरूप्यते, तेन सम्प्राप्यः फलरूपः एव मोक्षः वर्तते। एतच्च फलसिद्धिः अथवा एषा फलसिद्धिः अधिकारिणं विशेषतः आशास्ते। यत्किञ्चित् कर्म तत्र कश्चित् अधिकारी इति भवति। अधिकारी नाम फलस्वामी च। उदाहरणार्थं कश्चन ज्योतिष्टोमयागं करोति, तेन स्वर्गः लभ्यते। स्वर्गकामः ज्योतिष्टोमेन यजेत इति वेदवाक्यम् अस्ति चेत् तत्र ज्योतिष्टोमयागं कर्तुम् अधिकारी अपेक्षितः। तत्र सर्वेषाम् अधिकारः लभ्यते इति स्थितिः नास्ति। तत्र उदाहरणार्थं पूर्वमीमांसायाम् अवलोकयामः चेत् अधिकारी इत्यत्र अर्थी समर्थः विद्वान् यजेत इति वदन्ति। अर्थित्वं, सामर्थ्यं, विद्वत्वम् एतत्त्रयमपि अधिकारस्य अंशाः। एतत्त्रयं भवति चेदेव सः तस्मिन् यागे अथवा तस्मिन् कर्मणि अधिकारी भवति इति
विचाराः निरूप्यन्ते। समानरूपेण यत्र फलमस्ति तत्र तत्प्रापकः यः सः अधिकारी इत्युच्यते। अत्रापि मोक्षः फलं एषा फलसिद्धिः, मोक्षरूपा फलसिद्धिः अधिकारिणम् अपेक्षते इत्युक्तौ कश्चन समर्थः अधिकारी एव एतादृशं फलं प्राप्तुं योग्यः इत्यर्थः। अतः अनेन श्लोकेन ब्रह्मज्ञानरूपं फलम्, अत्र मोक्षः परमः पुरुषार्थः, तत्प्रापकं भवति ब्रह्मज्ञानं। ब्रह्मज्ञानरूपं यत् फलम् अथवा फलसिद्धिः वर्तते, एषा अधिकारिणम्, अस्मिन् मोक्षमार्गे यः अधिकारी तं विशेषतः अपेक्षते, आशास्ते। आशास्ते नाम अपेक्षते इत्यर्थः। तथा च अस्मिन् मार्गे देशकालाद्याः उपायाः सहकारिणः सन्ति इति निरूपयितुम् इच्छन्ति। यथा यदा अन्यानि कर्माणि अनुष्ठीयन्ते तदानीं देशः कालः एतेषां बोधनं क्रियते। पूर्वमीमांसायाम् अवलोकयामः चेत् यदा हवनीये जुहोति सायं जुहोति इति एकत्र कर्मणि देशस्य कालस्य च निरूपणं क्रियते। सायंकाले शुद्धे देशे तस्य अनुष्ठानं कर्तव्यम् इति वेदवाक्यानि अवलोकयामः चेत् तेभ्यः वाक्येभ्यः अयम् अंशः अस्माभिः अवगन्तुं शक्यते। समानरूपेण अत्र ब्रह्मज्ञानं प्राप्तुं ततः पूर्वं तत्र श्रवणमननादीनाम् अनुष्ठानं कर्तव्यं भवति। अतः यत्र संसारः भवति, उदाहरणार्थं गृहस्थः भूत्वा अन्यानि कर्माणि यदा कुर्वन् भवति तत्काले श्रवणमननादीनाम् अनुष्ठानं कर्तुं न शक्यते। यतः आसुप्तेरामृतेः कालं नयेद्वेदान्तचिन्तया इत्यादि वाक्यानि तत्र श्रूयन्ते। तर्हि वेदान्तानाम् अनुष्ठानं नाम मोक्षार्थं साधनभूतानाम् अनुष्ठानार्थं, श्रवणमननादीनाम् अनुष्ठानार्थं जनरहितः देशः अपेक्षितः। यत्र जनाः सन्ति तर्हि संसारविषयभूतेषु एव पदार्थेषु अस्माकं रतिः भवति। यदि वयं सन्न्यस्य अरण्ये भवामः अथवा जनरहिते देशे भवामः, तत्र श्रवणादीनाम् अनुष्ठानार्थं श्रवणमनन निदिध्यासन सरणौ एव समाधिः इति आगच्छति। तस्य च साधनार्थं जनैः रहितः देशः अपेक्षितः भवति। अतः तादृशः देशः, अपि च कालः, कालस्तु सर्वोऽपि सुकरः। इत्थं देशः कालः इत्यादयः अत्र आदिशब्देन अस्माकं सत्सङ्गादिषु भागग्रहणं, गुरोः यः उपदेशः वर्तते तस्य श्रवणं, सह पाठिभिः सह तस्य पुनः पुनः मननम्, इदं सर्वं गृहीतं भवति। अतः एते सर्वेपि देशः कालः आदिशब्देन गृह्यमाणाः सत्सङ्गादयः एते सर्वेपि फलसिद्धिं प्रति, ब्रह्मज्ञानप्राप्तिं प्रति अथवा आत्मसाक्षात्कारार्थम् उपायाः भवन्ति, सहकारिणः। मुख्यं साधनं यद्यपि देशः कालः इत्यादिकं न, तथापि सहकारिणः भूत्वा, मुख्यं साधनं न चेदपि सहायकसाधनत्वेन तिष्ठन्ति इति अनेन श्लोकेन विवक्षितः अर्थः वर्तते। अतः फलसिद्धिः या वर्तते, ब्रह्मज्ञानम् अथवा आत्मसाक्षात्कारः, अयम् अधिकारिणं विशेषतः अपेक्षते
अस्मिन् एतस्य प्रक्रियायाम् अस्मिन् प्रकारे देशः कालः आदिशब्देन गृह्यमाणाः अन्यान्यपि साधनानि उपायाः सहकारिणः भवन्ति इति कुत्र अस्माभिः प्रवर्तनीयं किं क्रियते चेत् अस्मिन् मार्गे अस्माकम् अधिकारः लभ्यते इति वक्तुम् इमं श्लोकम् आचार्याः निरूपितवन्तः। इत्थं योजना वर्तते श्लोकस्य। पुनरपि श्लोकं पठामि, शृण्वन्तु। अधिकारिणवाशास्ते फलसिद्धिर्विशेषतः उपाया देशकालाद्याः सन्त्यस्मिन् सहकारिणः इति 14 श्लोकः। अत्र भवतां यदि प्रश्नः अस्ति इदानीमपि प्रष्टुमर्हन्ति। कोऽपि प्रश्नः अस्ति वा? अस्तु, अग्रिमः श्लोकः अहं पाठयामि। रामप्रिया महोदय अन्म्यूट् कृत्वा अनुवादं कुर्वन्तु। अतो विचारः कर्तव्यो जिज्ञासोरात्मवस्तुनः समासाद्य दया सिन्धुम् गुरुं ब्रह्मविदुत्तमम्। अस्तु, पुनः पठामि, शृण्वन्तु। अतो विचारः कर्तव्यो जिज्ञासोरात्मवस्तुनः समासाद्य दया सिन्धुं गुरुं ब्रह्मविदुत्तमम् इति अधिकारप्राप्त्यनन्तरं कुत्र प्रवर्तना अस्माकं भवेत् इति अनेन श्लोकेन पुनरपि निरूपणं कुर्वन्ति। पश्यन्तु, अस्य श्लोकस्य योजना एवं वर्तते। अतः ब्रह्मविदुत्तमं दयासिन्धुं गुरुं समासाद्य जिज्ञासोः आत्मवस्तुनः विचारः कर्तव्यः इति। अतः इत्युक्तौ यतः योग्यता समीचीना भवति चेदेव अस्मिन् मार्गे फलसिद्धिः अधिकारिणम् अपेक्षते इति स्थितिः। अतः ब्रह्मविदुत्तमं गुरुं अभिगच्छेत्। अहं पूर्वमपि इमां श्रुतिम् उदाहृतवान्। तद्विज्ञानार्थं सगुरुमेवाभिगच्छेत् समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठम् इति श्रुतिः वर्तते। मुण्डकोपनिषदि सा श्रुतिः वर्तते। सा अपि श्रुतिः ब्रह्मविद्यां प्राप्तुं गुरोः सविधे गमनम् अनिवार्यम् इति निरूपयति। अत्र केषाञ्चन प्रश्नः स्यात्। यदि कश्चित् स्वयमेव विद्वान् वर्तते तर्हि तेन मोक्षमार्गे स्वयमेव गन्तुं शक्यते, गुरोः आवश्यकता का वर्तते इति कस्यचन जिज्ञासा स्यात्। यद्यपि बहूनां मन्दानाम् एतन्मार्गगमनार्थं गुरोः आवश्यकता वर्तते एव, तथापि कश्चन तथा विद्वत्तां प्राप्तवान् स्वयमेव वेदाङ्गानाम् अध्ययनेन एतादृशं सामर्थ्यं प्राप्तवान्, तर्हि तस्मै आत्मसाक्षात्कारमार्गे मार्गनिर्देशनं कर्तुं गुरोः आवश्यकता का वर्तते इति कस्यचन प्रश्नः स्यात्। अतः तत्र श्रुतिः स्वयम् उत्तरं वदति। आचार्यवान् पुरुषो वेद
तस्य तावदेव चिरं यावन्न विमोक्ष्ये अथ संपत्स्ये इति। एषा श्रुतिः छान्दोग्योपनिषदि वर्तते। तत्र एवं निरूपयति, यस्य एव वेदान्तमार्गे वर्तमानस्य मुमुक्षोः गुरोः उपकारः वर्तते, गुरोः साहाय्यं वर्तते, सः एव ब्रह्म सम्यक् ज्ञातुं शक्नोति, ब्रह्मविद् भूत्वा ब्रह्म च भवितुम् अर्हति। इतरस्य न। तदर्थम् एकम् उदाहरणमपि दर्शयति। तत्र गान्धाराः इति देशः, तत्रत्यं कञ्चन केचन चोराः ततः अपहृत्य दूरं नयन्ति। दूरं यदा नयन्ति तत्र अरण्ये एकत्र तं नेत्रयोः बन्धयित्वा वृक्षं प्रति बद्ध्वा च गच्छन्ति। तदनन्तरं कश्चन तत्र आगतः तस्य विमोचनं करोति। विमोचनानन्तरं तत्र एतावता बद्धः यः गान्धारदेशात् अपहृत्य आनीतः पुरुषः, तेन कस्मिन् मार्गे गन्तव्यम् इति न ज्ञायते। यतः सः यदा अरण्यं प्राप्तवान् अज्ञात्वा तत्र अन्यैः प्रापितः। अतः इदानीं सः अन्यं जनं पृष्ट्वा एव, मार्गदर्शिनं पृष्ट्वा एव स्वकीयं देशं गन्तुं शक्नोति। अत्र परिस्थितिद्वयमपि अवलोकनीयम्। मार्गं बोधयितुं गुरोः आवश्यकता वर्तते, किञ्च गुरुः यद् बोधयति तदवगन्तुम् अस्माकं सामर्थ्यमपि अपेक्षितम्। यथा तत्र मार्गदर्शकः पूर्वस्यां दिशि गच्छतु इति वदति चेत् पूर्वादिक् का, तत्र गत्वा ततः अग्रिमं ग्रामं कथमहं गच्छेयम् इत्यादि विद्यावानेव गुरुणा उक्तम् अवगन्तुं शक्नोति। तादृशं कश्चन गुरुः बोधयति चेदेव सः शिष्यः तेन मार्गेण गत्वा स्वकीयं स्थानं प्राप्तुं शक्नोति। अतः एवमेव संसारसागरे द्वैतात्मिके अविद्याकार्ये वयं सर्वेपि प्रक्षिप्ताः। यस्य आत्मसाक्षात्कारः नास्ति सः यावान् वा विद्वान् भवतु, सः संसाररूपकान्तारे, संसारारण्ये नष्टः वर्तते। अतः एतस्मात् केन मार्गेण गन्तव्यमिति अवश्यं तद्वान् कश्चन, ब्रह्मज्ञानवान् कश्चन आचार्यः बोधयेत्। अतः कियद्वा सः व्युत्पन्नः भवतु, अत्र गुरोः अनुग्रहः मार्गदर्शनम् अपेक्षितमेव इति श्रुतिः आचार्यवान् पुरुषो वेद इत्यादि वाक्येन इमम् अंशं दृढं करोति। अतः एव तद्विज्ञानार्थं सः गुरुमेव अभिगच्छेत्। समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठम्। तत्र श्रुत्या उपदिष्टान् अंशानेव अत्र स्वकीयश्लोके शङ्कराचार्याः निवेशितवन्तः। पश्यन्तु, श्रोत्रियं ब्रह्मनिष्ठम् इति श्रुतौ विद्यमानः शब्दः। तत्र ब्रह्मनिष्ठः इति चेत् ब्रह्मज्ञानं सततम् अनुवर्तमानः, ब्रह्मभावनायामेव निरन्तरं यः ध्यानं करोति सः ब्रह्मनिष्ठः भवति। अत्रापि ब्रह्मविदुत्तमम् इत्यनेन सः अंशः ज्ञातव्यः। ब्रह्मविदुत्तमम्, ब्रह्मविद् नाम ब्रह्म ज्ञानवान्, विदुशब्दस्य ज्ञानम् इत्यर्थः। ब्रह्मविद् नाम ब्रह्मज्ञानी। ब्रह्मविदः ये च यावन्तश्च सन्ति तेषु यः उत्तमः निरन्तरं नियतरूपेण ब्रह्मणि निष्ठः गुरुः, स च गुरुः दयासिन्धुः। यदि अस्मासु अथवा शिष्येषु दयावान् नास्ति तेन मार्गप्राप्तिः दुर्लभा। अतः
यः गुरुः कर्णालुः तादृशं गुरुम् एव समभिगच्छेत्। गुरुः इति शब्दस्य अर्थः अत्यन्तं प्रसिद्धः एव वर्तते। कुशब्दस्तन्धकारः स्यात्, ऋशब्दस्तन्निरोधकः, अन्धकारनिरोधित्वात् गुरुरित्यभिधीयते। अतः अत्र अस्माकम् अज्ञानम् एव अन्धकारः। अहं ब्रह्मास्मि इति वस्तुतः न जानीमः। ब्रह्मविषयकम् अज्ञानम् अथवा मम स्वरूपविषयकम् अज्ञानमेव अस्मासु अन्धकारेण वर्तते। तादृशम् अन्धकारं निरोधितुं, निषेधितुं, निवार्य बहिः क्षेप्तुं यः समर्थः सः गुरुः भवति। तादृशं गुरुं समासाद्य सम्यग्रूपेण परम्परापूर्वकम् आसाद्य तन्निकटं गत्वा आत्मवस्तुनः विचारः कर्तव्यः। आत्मा एव वस्तु, आत्मवस्तु। तस्य षष्ठी एकवचनम् आत्मवस्तुनः। तत्र जिज्ञासोः सकाशात् जिज्ञासोः आत्मविचारः, आत्मवस्तुनः विचारः कर्तव्यः इति अनेन बोध्यते। पूर्वस्मिन् श्लोके फलप्राप्तिः स्वयं ब्रह्म विज्ञानमार्गे अधिकारिणम् अपेक्षते इत्युक्त्वा तन्मार्गे गन्तुं गुरोः आवश्यकता वर्तते। तन्निकटं गत्वा तस्मादेव वेदान्तानां तात्पर्यं कथमस्ति, वेदान्तेषु अज्ञाताः शब्दाः ये ब्रह्मबोधकाः सन्ति तेषां विज्ञानात्, कदाचित् ब्रह्मबोधकाः अपि शब्दाः अन्यान् पदार्थान् बोधयन्ति, तदानीमपि एतेषां शब्दानां, एतेषां वाक्यानाम् अन्येषु अर्थेषु निष्ठा नास्ति। एतानि वाक्यानि अथवा एते शब्दाः निर्गुणं ब्रह्मैव बोधयन्ति इति गुरोः सकाशात् बोधनं भवति चेदेव वेदः अथवा वेदान्ताः तात्पर्येण किं बोधयितुम् इच्छन्ति इति विचारः अवगन्तुं शक्यते। तस्मात् गुरोः निकटं गत्वा तत्रैव आत्मवस्तुनः विचारः कर्तव्यः इति अनेन श्लोकेन विचारः स्थापितः। पुनः योजनां पठित्वा श्लोकं पठामि। अतः ब्रह्मविदुत्तमं दयासिन्धुं गुरुं समासाद्य जिज्ञासोः आत्मवस्तुनः विचारः कर्तव्यः इति विधानमेव कुर्वन्ति। श्लोकं पठामि। अतो विचारः कर्तव्यो जिज्ञासोरात्मवस्तुनः समासाद्य दयासिन्धुं गुरुं ब्रह्मविदुत्तमम् इति 15 श्लोकः। अत्र किमपि पदं न ज्ञातं चेत् वक्तुमर्हन्ति, अन्यथा अग्रे गच्छामः। कोऽपि प्रश्नः अस्ति वा? समीचीनम्। अग्रिमः श्लोकः। रामप्रिया महोदय। आम्, अत्र पदविभागः किञ्चित् कर्तव्यः। शृण्वन्तु। मेधावी पुरुषो विद्वान्, मेधावी पुरुषो विद्वान्, ऊहापोह विचक्षणः, ऊहापोह विचक्षणः, अधिकार्यात्मविद्यायाम्, अधिकार्यात्मविद्यायाम्, उक्तलक्षणलक्षितः, उक्तलक्षणलक्षितः। क्षम्यताम्, अत्र लक्षणः इति जातं, लक्षितः इति अपेक्षितम्।
उक्तलक्षण हरि ओम्। मम ध्वनिः श्रूयते वा महोदय? आम्, इदानीं श्रूयते महोदय, मध्ये किञ्चित्। आम् आम्। मेधावी पुरुषो विद्वान् मेधावी पुरुषो विद्वान् ऊहापोहविचक्षणः ऊहापोहविचक्षणः अधिकार्यात्मविद्यायाम् अधिकार्यात्मविद्यायाम् उक्तलक्षणलक्षितः। उक्तलक्षणलक्षितः। समीचीनम्। मेधावी पुरुषो विद्वान् ऊहापोहविचक्षणः अधिकार्यात्मविद्यायाम् उक्तलक्षणलक्षितः इति षोडशः श्लोकः वर्तते। अत्र पूर्वतनश्लोकसङ्गतिम् आदाय गुरोः तत्रापि ब्रह्मनिष्ठस्य करुणानुभूतस्य गुरोः एव यथा अपेक्षा वर्तते तथैव तेनैव क्रमेण स्वयं तच्छिष्यः अपि यः मोक्षं प्राप्तुम् इच्छति अधिकारी सोऽपि कीदृशः भवेत्? मोक्षं प्राप्तुं प्रयत्नं कुर्वतः पुरुषस्य के अंशाः भवेयुः? यथा पूर्वोक्तरूपेण कश्चन यागः कर्तव्यः चेत् तदिच्छा अपेक्षिता, तत्करण सामर्थ्यम् अपेक्षितं, सः यागः कथं कर्तव्यः इति तद्विषयकं ज्ञानमपि अपेक्षितम्। तथा अत्र मोक्षमार्गे यः प्रवेष्टुम् इच्छति, आत्मविद्यां प्राप्तुम् इच्छति, सः अधिकारी कथं भवेत् इति अत्र विशेषणैः द्वारीकृत्य विशेषणान् द्वारीकृत्य आचार्याः उद्बोधयन्ति। मेधावी विद्वान् यः पुरुषः आत्मविद्यायाम् अधिकारी भवितुम् इच्छति सः स्वयं मेधावी भवेत्। मेधावी इत्यनेन यः पुरुषः गुरुणा उक्तं श्रुत्वा अवगन्तुं सामर्थ्यवान् सः विवक्षितः। श्रुतञ्च निरन्तरं स्मर्तुं सामर्थ्यवान् अपेक्षितः, स एव मेधावी इत्यनेन उच्यते। सः मेधावी विद्वान्, विद्वान् इत्युक्तौ विद्यावान् इति विवक्षितः अर्थः। अनेन च वेदादीनाम् अध्ययनकरणं विवक्षितम्, अथवा वेदान्तानां वा यः अर्थः बोध्यते तात्पर्येण विवक्षितः अर्थः तज्ज्ञातुं समर्थः इत्यभिप्रायः विवक्षितः। इत्थं सः मेधावी, श्रुतम् अर्थं धर्तुं समर्थः, विद्वान् शास्त्रे वेदान्तानाम् अध्ययनात् प्राक् तदपेक्षित इतरवेदाङ्गानां वा अन्येषां शास्त्राणां वा अध्ययनकरणं विद्वान् इति शब्देन विवक्षितम्। यतः वेदानां वा वेदान्तानां वा अर्थः तदा एव अवगन्तुं शक्यते यदा तद् तेषां शब्दानाम् अर्थः अस्मिन् वर्तते इति ज्ञातुं सामर्थ्यं भवति। एतेषां शब्दानाम् अस्मिन् पदार्थे एव सम्बन्धो वर्तते इति विचारः तदा अवगन्तुं शक्यते व्याकरणं, न्यायः, इत्थं
तदुपकारिभूतानाम् इतरेषां शास्त्राणाम् अध्ययनं कृतं भवति। अतः अन्येषां शास्त्राणाम् अध्ययनेन लब्धप्रज्ञः एव विद्वान् अत्र अधिकारी भवति। अत्र तृतीयं विशेषणं वर्तते ऊहापोहविचक्षणः। ऊहः अपोहः विचक्षणः इति त्रिधा विभागं कुर्मः चेत् ऊहापोहौ इति मिलित्वा पदद्वयं स्वीकुर्मः। ऊहः अपोहः इति शब्दस्य यद्यपि अन्यत्र कदाचित् अन्यः अर्थः श्रुतः स्यात्। उदाहरणार्थं पूर्वमीमांसाशास्त्रे यदा प्रकृतियागानन्तरं विकृतियागप्रसङ्गः श्रूयते तस्मिन् प्रकरणे यदि कानिचन अंगानि न सन्ति तदानीं प्रकृतियागे उक्तानाम् अंगानां स्वीकरणं कर्तव्यम्। तत्र यादृशी देवता निरूपिता तत्तुल्या देवता एव अत्रापि स्वीकर्तव्या। तत्र साधनाकांक्षायां यानि अंगानि द्रव्याणि वा उपयुज्यन्ते तेषामेव विनियोगः अत्रापि विकृतियागे कर्तव्यः। अथवा तत्र इति कर्तव्यताकांक्षायां तत्र तिस्रः आकांक्षाः भवन्ति यागकरणकाले अथवा वाक्यविचारणकाले साध्याकांक्षा साधनाकांक्षा इति कर्तव्यताकांक्षा इति। तेषां परिचयं पश्चात् अनन्तरं अग्रिमासु कक्षासु करिष्यामि। इति कर्तव्यताकांक्षायां वा यदि अन्यानि वस्तूनि अथवा प्रयाजादयः अनुष्ठीयन्ते तेषामेव अनुष्ठानं विकृतियागेषु अपि कर्तव्यम् इति वेदे अथवा शास्त्रे एकः नियमः अथवा एका व्यवस्था। इदं सर्वं कर्तुम् ऊहकरणसामर्थ्यम् अपेक्षितम्। उदाहरणार्थं सूर्याय इति प्रकृतियागकाले उक्तं चेत् अत्र विकृतियागे निरूपितां देवताम् आदाय अग्नये इति चतुर्थी अन्तत्वेन परिणामकरणसामर्थ्यं ज्ञायेत्। प्रकृतिवद् विकृतिः कर्तव्या इति तत्र अतिदेशशास्त्रं वर्तते। तादृशशास्त्रसहायकपूर्वकम् ऊहं कर्तुं सः शक्नोति इति अन्यत्र प्रसिद्धिः। किन्तु अत्र ऊहापोहः इत्यनेन वाक्याभासेभ्यः वाक्यानां पृथक्करणं। वेदवाक्यम् अन्यत्र तात्पर्यवत् इति कदाचित् भाति। कर्मसु एव वेदवाक्यानां तात्पर्यं वर्तते। स्वर्गादिफलमेव प्राप्तव्यम् इति बोधयितुं वेदः इच्छति इति कर्मकाण्डे विद्यमानानां वाक्यानाम् अवलोकनेन सः अर्थः अस्माभिः ज्ञायेत। किन्तु तत्र अथवा द्वैत अंशबोधकवाक्यानि कानिचन सन्ति। तेषां वाक्यानाम् अद्वैततत्त्वे तात्पर्यं नास्ति, द्वैते एव तात्पर्यमस्ति इत्यपि कदाचित् अस्माकं भावना स्यात्। अतः ऊहापोहौ यदि कर्तुं समर्थः वर्तते पुरुषः तदानीं द्वैतात्मत्वं यानि वाक्यानि बोधयन्ति तानि वस्तुतः तात्पर्यवन्ति न भवन्ति। येषामेव वाक्यानां शक्त्या लक्षणया वा अद्वैततत्त्वे बोधने तात्पर्यं वर्तते तेषामेव वाक्यानां तात्पर्यग्रहणम् अथवा अन्येषां वाक्यानां तात्पर्यग्राहकलिङ्गानाम् अनुसारेण अद्वैततत्त्वे व्यवस्थापनं कर्तुं यः समर्थः भवति सः ऊहापोहयोः विचक्षणः भवति। अपोहः नाम निराकरणम्,
मानान्तरं प्रमाणान्तरं यदस्ति द्वैतात्मबोधकं तं निराकर्तुं यस्य सामर्थ्यं वर्तते, यः बुद्धिमान् सः ऊहापोह विचक्षणः इति वर्तते। अन्ततो गत्वा सुलभतया वक्तव्यं चेत् तर्ककरणेषु तर्ककरणप्रक्रियायां मीमांसा नाम वेदवाक्यविचारः, तादृश प्रसंगेषु यः समर्थः स एव ऊहापोह विचक्षणः अत्र अधिकारी भवति। अन्यद्विशेषणं वर्तते उक्तलक्षणलक्षितः। प्रथमं विशेषणमस्ति मेधावित्वं, द्वितीयं लक्षणमस्ति विद्वत्ता, तृतीयं लक्षणमस्ति ऊहापोह विचक्षणत्वं, चतुर्थं लक्षणमस्ति उक्तलक्षणलक्षितत्वं। पश्यन्तु, पूर्वम् अष्टमः श्लोकः यदा पाठितः तस्मात् श्लोकादारभ्य 15 श्लोकपर्यन्तम् अधिकारिणः लक्षणानि कानिचन निरूपितानि। यथा अतो विमुक्त्यै प्रयतेत विद्वान् सन्न्यस्तबाह्यार्थसुखस्पृहः सन् सन्तं महान्तं समुपेत्य देशिकं तेनोपदिष्टार्थसमाहितात्मा इत्यनेन बाह्येषु अर्थेषु त्यागः कर्तव्यः। तत्र किं रूपरस शब्दस्पर्शादिषु विषयेषु आसक्तिः त्यक्तव्या इति एकः अंशः उक्तः। अनन्तरं 9मे श्लोके उद्धरेदात्मनात्मानं मग्नं संसारवारिधौ योगारूढत्वमासाद्य सम्यक् दर्शननिष्ठया इति कथनेन योगारूढत्वं निरूपितं। योगारूढः भवेत्। योगारूढत्वम् इत्यनेन मया अन्यः अपि अर्थः भगवद्गीतावचनात् निरूपितः। यदा हि नेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते इति वचनेन सः पुरुषः बाह्येषु विषयेषु आसक्तः नैव स्यात्। यदि कर्माणि करोति तेषां फलं मम कृते भवतु इति सः न इच्छेत्। तादृशः अंशः भवेत्। अनन्तरं सन्न्यस्य सर्वकर्माणि भवबन्धविमुक्तये यत्यतां पण्डितैर्धीरैः अभ्यास उपस्थितेन नियमेन आत्मज्ञानप्राप्त्यर्थं प्रयत्नः अपेक्षितः। बाह्येषु अर्थेषु बुद्धिं परित्यज्य अन्तरात्मानं द्रष्टुं सामर्थ्यं सम्पादनीयम् इति निरूपितं। तदनन्तरम् अन्येषु कर्मसु अस्य प्रवृत्तिः न भवेत्, ब्रह्मसंस्था केवलं भवेत् इत्यपि अंशः निरूपितः। एवमेव अष्टमश्लोकादारभ्य एतत् श्लोकपर्यन्तमपि 15 श्लोकपर्यन्तमपि गुरोः इत्यादिकम् एवं रूपेण ये अंशाः निरूपिताः, यानि लक्षणानि उक्तानि, एतेषां लक्षणानां संग्रहः यत्र वर्तते अथवा यस्मिन् पुरुषे एतानि लक्षणानि अन्वितानि भवन्ति तादृशः पुरुषः अस्याम् आत्मविद्यायाम् अधिकारी भवति। सः एव पुरुषः स्वकीयेन प्रयत्नेन गुरोः सकाशात् विद्याम् अर्जयन् मुक्तः भवितुं समर्थः। स एव च अधिकारी। तादृशम् अधिकारिणम् एव फलप्राप्तिः अथवा फलसिद्धिः आत्मज्ञानं यद्वर्तते, आत्मसाक्षात्कारः इति वा यः वर्तते सः अपेक्षते, आशास्ते इति अनेन श्लोकेन निरूपयितुम् इष्टः अंशः इति अयं 16 श्लोकः। पुनः योजनां पठित्वा श्लोकं पठामि। मेधावी विद्वान् ऊहापोह विचक्षणः उक्तलक्षणलक्षितः पुरुषः आत्मविद्यायाम् अधिकारी भवति इति अस्माभिरेव आहार्यं चिन्तनीयम्।
इति अस्य श्लोकस्य योजना। श्लोकं पुनः पठामि, श्रद्धया शृण्वन्तु। मेधावी पुरुषो विद्वान् ऊहापोह विचक्षणः अधिकार्यात्मविद्यायाम् उक्तलक्षणलक्षितः इति षोडशः श्लोकः। एतदग्रिमः अधिकारनिरूपणे अन्तिमश्च श्लोकः वर्तते। इमं श्लोकं पाठयामि। रामप्रिया भगिनी अनुवादं करोतु। आमां। विवेकिनो विरक्तस्य विवेकिनो विरक्तस्य क्षमादिगुणशालिनः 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 मुमुक्षोरेव हि ब्रह्म मुमुक्षोरेव हि ब्रह्म जिज्ञासा योग्यता मता। जिज्ञासा योग्यता मता। पुनः पाठयामि। विवेकिनो विरक्तस्य विवेकिनो विरक्तस्य क्षमादिगुणशालिनः क्षमादिगुणशालिनः मुमुक्षोरेव हि ब्रह्म मुमुक्षोरेव हि ब्रह्म जिज्ञासा योग्यता मता। जिज्ञासा योग्यता मता। मता इति अल्पप्राणम्। अस्तु। अत्र अनेन श्लोकेन मुख्यरूपेण ब्रह्मजिज्ञासायाम् एकस्य अधिकारिणः का योग्यता भवेत् इति स्पष्टं निर्देशं कुर्वन्ति आचार्याः। विवेकिनः विरक्तस्य क्षमादिगुणशालिनः मुमुक्षोः एव हि ब्रह्मजिज्ञासा योग्यता मता इति श्लोकस्य योजना। अत्र यदि वयं विभज्य पृथक् पृथक् गुणम् आदाय अवलोकयामः तर्हि चत्वारः अंशाः अवगम्यन्ते। प्रथमम्, अधिकारी कीदृशः भवेत् इत्युक्तौ विवेकी भवेत्। विवेकः यस्य वर्तते सः विवेकी। द्वितीयं पदम् अवलोकयन्तु। विरक्तस्य अर्थात् यः विरक्तः। विरक्तः इत्युक्तौ वैराग्यं यस्य वर्तते। विरक्तिः नाम वैराग्यं। विरक्तिः अस्य अस्ति इति सः पुरुषः विरक्तः। तस्य विरक्तस्य इति षष्ठी एकवचनम्। तृतीयं विशेषणं वर्तते क्षमादिगुणशालिनः इति। क्षमादिगुणशालित्वम् अत्र तृतीयं विशेषणम्। क्षमः आदिः येषां गुणानां ते गुणाः क्षमादिगुणाः। क्षमादिगुणाः अस्मिन् सन्ति इति क्षमादिगुणशाली। अतः क्षमादिगुणशालित्वम् इति तृतीयः अंशः। चतुर्थः मुमुक्षोः इति निरूपितं। तेन मुमुक्षुः इति अधिकारी अवगम्यते। तस्मिन् विद्यमानः अंशः मुमुक्षा। प्रथमम् अवलोकयन्तु। विवेकः, द्वितीयं वैराग्यं, तृतीयं क्षमादिगुणशालित्वं, चतुर्थं मोक्तुम् इच्छा। एते चत्वारः अंशाः सन्ति चेदेव सादृशी योग्यता ब्रह्म ज्ञातुम् इच्छां कर्तुं योग्यता भवति। ब्रह्मणः जिज्ञासा ब्रह्म जिज्ञासा। जिज्ञासा नाम ज्ञातुम् इच्छा। ज्ञातुम् इच्छा जिज्ञासा। ब्रह्म विषयिणी ब्रह्म कर्मिका जिज्ञासा ब्रह्म जिज्ञासा।
ब्रह्मजिज्ञासार्थम् इतः परं मया ब्रह्मजिज्ञासा कर्तव्या इति कदा चिन्तयितुं शक्नुमः? अथवा कश्चन इतः परं ब्रह्मजिज्ञासां कर्तुं समर्थः इति कदा भवति इति यदि अवलोकयामः, अयं श्लोकः तत्र विवेकं ददाति, तत्र स्पष्टं निरूपणं करोति। यस्य पुरुषस्य विवेकः वर्तते, यस्य पुरुषस्य विरक्तिः अर्थात् वैराग्यं वर्तते, यस्मिन् पुरुषे शमादयः गुणाः, शमः इति एकः गुणः, एवं तेषां गुणानाम् एकः सङ्ग्रहः वर्तते। ते सः सङ्ग्रहः कीदृशः इति अग्रिमेषु श्लोकेषु निरूप्यते एव। तादृशानां गुणानां सामर्थ्यम् अथवा तादृशां गुणानाम् अस्मासु सम्पादनम् इति तृतीयः अंशः। मुमुक्षा एते चत्वारः अंशाः यदि भवन्ति, अत्र उक्तस्य प्रत्येकं पदस्यापि अर्थः अग्रिमप्रकरणे अस्माभिः दृश्यते। एते अंशाः भवन्ति चेत् इतः परं सः पुरुषः ब्रह्मजिज्ञासां कर्तुं शक्नोति इति अनेन श्लोकेन स्पष्टीक्रियते। अतः ब्रह्मजिज्ञासार्थं योग्यता का इति यदि प्रश्नः भवति, तर्हि एते चत्वारः अंशाः तत्र सहकुर्वन्ति। वयमत्र सुलभतयापि द्रष्टुं शक्नुमः। विवेकः यस्य वर्तते सः विवेकी। तर्हि विवेकः नाम कः इति चेत् पूर्वतन श्लोकेषु अपि अयमंशः अस्माभिः दृष्टः। विवेकः नाम नित्यानित्यवस्तुविवेकः। किं नित्यं किम् अनित्यम् इति ज्ञानं, भेदज्ञानं, भेदेन स्पष्टज्ञानं। द्वितीयमस्ति वैराग्यं। यदनित्यं वर्तते तेभ्यः विषयेभ्यः अस्माकं वैराग्यम् इति द्वितीयः अंशः। तृतीयः अंशः शमादयः केचन गुणाः सन्ति, षड्गुणाः सन्ति तस्मिन् गणे, गुणानां गणे तेषां गुणानां सम्पादनं। मुमुक्षा इत्युक्तौ तु मोक्तुम् इच्छा। संसारसागरात् अयमेकः बन्धः, अस्मात् बन्धात् अहं मोक्तुम् इच्छामि, मम बन्धनम् इदं नाशयितुम् इच्छामि इति इच्छा एव दृढकरी इच्छा, प्रवृत्तिपर्यन्ता इच्छा। केषाञ्चन येषाम् आपाततः ज्ञानं भवति, अहमपि मोक्षं प्राप्तुम् इच्छामि इति ज्ञानं स्यात्, इति इच्छा स्यात्। तथा सामान्या इच्छा न विवक्षिता। या इच्छा प्रवृत्तिपर्यन्ता वर्तते तादृशी मुमुक्षा एव अत्र चतुर्थ साधनत्वेन विवक्षिता। अतः एते चत्वारः अंशाः यस्य पुरुषस्य वर्तन्ते, तः सः एव पुरुषः योग्यः। तस्य पुरुषस्य योग्यता का इति यदि पृच्छन्ति, तर्हि एषा एव सा योग्यता भवति, चतुर्णाम् अंशानां सम्पादनम्। एतानि एव साधनानि, साधनचतुष्टयम् इति अस्माभिः श्रुतं स्यात्। इतः परम् अग्रिमकक्षायां सः एव विचारः विस्तरेण निरूप्यते। तदर्थं साधनत्वेन एते चत्वारः अंशाः विवक्षिताः। एतेषां विचारम् अग्रिमेषु श्लोकेषु वयं विस्तरेण कुर्मः। पुनः योजनां पठित्वा श्लोकं पठामि। विवेकिनः विरक्तस्य शमादिगुणशालिनः मुमुक्षोः एव हि ब्रह्मजिज्ञासा योग्यता मता। मता नाम विद्वद्भिः, ये शास्त्र पारंगताः, तैः निश्चितः निर्णीतश्च अंशः इति स्पष्टं भवति। श्लोकं पुनः पठामि। विवेकिनो विरक्तस्य शमादिगुणशालिनः मुमुक्षोरेव हि ब्रह्मजिज्ञासा योग्यता मता। ब्रह्मजिज्ञासा योग्यता इति एकमेव पदं। ब्रह्मजिज्ञासा योग्यता मता इति चत्वारः श्लोकाः
अद्यतनपाठे अस्माभिः पठिताः वर्तन्ते 14, 15, 16, 17। अत्र कक्षायाः मङ्गलं करिष्यामि। तदनन्तरं प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्।